कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्दभाग्यं जनानाम्. When we think of
प्रसूत पशुपालिका निवृतमारुदपालिका मपावृतकवाटिका पशुपवाटिका माविशा भवन्तमयमर्पयं प्रसवतल्पकिं तत्परां कपटकन्यकां स्वपुरमागतो वेदतः
भावविलासहृतात्मभिर्युवतिभिः प्रतिरोधुमपारिता सदमसौ भवनान्तरिषिरुषि प्रददुषि भवति कपटात्मने
Thank you.
गोदाकुलास्तुदनु गोपरणामनीष्टपाषाण पृष्ठभुवि देहवतीस्तविष्टं प्रेक्षन्तहन्त निपतन्तमभूष्य वक्षसि क्षीणमेव च मृदु मृदु विहसन्तौ मृदु मृदु विहसन्तौ उन्मिषदन्तवन्तौ वदनपतितकेशौ वदनपतितकेशौ दृश्यपादाब्जदेशौ भुजगलितकरान्तव्यालकङ्कणाङ्कौ मतिमहरदम् उच्चैः पश्यता विश्वकृता द्रुतगतिषु पतन्तौ द्रुतगतिषु पतन्तौ उत्थितौ लिप्तपङ्कौ गिरिमुनिभिरपङ्कैः
सस्मितं वन्द्यमानं द्रुतमथजननीभ्या द्रुतमथजननीभ्या सानुकम्पं गृहीतौ मुहुरपि परिहृतौ द्रायुमां चुम्बितौ च प्रतिनवनवनीतं गोपिका दत्तमिच्छन् नलपदमुपगाय कोमलं पापि नृत्यम् वचननवविपक्वं दुग्धम् अपि यापि वस्त्वम् ऐते सकलै विनिश्चिते विमतिश्चेद्वदनम् विदार्यता इति मातृ विभत्सितो मुखम् विकसत् पद्मनिभम् यदा
क्वचित् बलमम्बुधिः क्वचित् क्वचिदप्रमुखचित्रसादनं मनुजादनुजाः क्वचित् सुरादधिषे किन्नरराधरारणे
श्री कृष्णाय नमः। प्रभु प्रभु मीश वृन्दावनमीश कुन्दप्रसूनकुन्दप्रमुखद्रुमौघम् अमोदताः शाद्वलसान्द्रलक्ष्म्या हरिमणिकुक्तिमपुष्टशोभम् कैरितकन्यां समलोकयस्त्वम् मयूरकीकाशतलोभनीयम् मयूखमानाशबलं मणीना मयूरकीकाशतलोभनीयं मयूखमानाशबलं मणीना विरिञ्चलोके स्पृशमुच्चैश्वर्यैर्गीतं च गोवर्धनं दीक्षतास्त्वम् जय जय कृष्णा जय हरे कृष्णा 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 शोभम् कृष्णा कृष्णा शोभम् कृष्णा जय जय कृष्णा जय हरे कृष्णा जय जय कृष्णा जय हरे कृष्णा जय जय कृष्णा जय हरे कृष्णा ुड
విషయం కిట్ట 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 తక్క తకచం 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 జుండు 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 తక్క తకచం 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 కిట్ట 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 చం జుండు జుండు తకచం కిట్ట కిట్ట తకచం జుండు జుండు తకచం అదిలో ఎప్పదాలు ఏ నచటం నల్లల్లు యమనో యరుచ లతవారి మికు రతరన్య పతాలు అదిలో
कदाचिद्रोहानात् विहितमखसंभारविभवान् निरीक्ष्य त्वं शौरे मघवमदमुध्वंसि कुमराः विजानन्नप्येतान् विनयमृदुनन्दादि पुष्पानपृच को वायं जनक भवतामुद्यम इति भगवद्वाचं श्रुत्वा भगवतीं दास्यति पशुपाद विजेन्द्रालचन्तो बलिमदगुरुचैः क्षितिवृते यदुप्रादक्ष्ण्या सुभृशमनमन्नादरयुता स्वमादशैलात्मा बलिमखिल मा वीरपुरतः
नियतली विश्वासी पशुपाल अहो किन्ना या योगी संचित्य निवसन् मरुद्गेहादिश प्रणुदमुरवैरिं मम गदा वैरिं मम गदा स्वध्वपूर्णवकलाय कोमलं श्रीमदो अनवशेष मोहनं ब्रह्मदत्वरचिन्मुधात्मकं वीक्षसं पूरन्तलं एकते अवतिदत्त हृष्टया वदतेन आसुर्गेचना वेणुनाद उपगत मूर्त अतिलास कलया
श्रीतारमणिभूषणे सम्मतेन कृतपुष्पार्शवनमुन्मिषद्विषदाकुलम् चिन्मये त्वयि निलीयमानमिव सम्मोहसवधूतुलम् कापिगण्डमुपि सन्निधाय निजगण्डवाकुलितकुण्डलम् पुण्यपूरनिर्यण्डवापदगूगचर्पितरसावृतम् इन्दिराभिहृतिमन्दिरम् भुवनमन्दरम् विकटनादरे वामवाव्यतरुरङ्गनालकि योगीन्द्राणां त्वदङ्गेषु अधिकसुमधुरं मुक्तिभाजां निवासो भक्तानां कामवर्षदितरुति सलयं नादते पादमूलम् नित्यं चित्तस्थितं मे पवनपुरपते कृष्णा कारुण्यसिन्धो कृत्वा निःशेषतापान् प्रतिशतु परमानन्दसन्दोहलक्ष्मी अज्ञात्वा ते महत्त्वं यतिगनिगदितं विश्वनाथक्षमेकाः सोऽस्त्रं चैतसहस्रोत्तरम् अधिकतरं त्वत्प्रसादाय भूयात् त्वेधा नारायणीयं श्रुतिषु च जनुषा सुत्यता वर्णनेन स्फीतं लीलावतारैः इदमिह गुरुताम् आयुरारोग्यसौख्यम् स्फीतं लीलावतारैः इदमिह गुरुताम् आयुरारोग्यसौख्यम् स्फीतं लीलावतारैः इदमिह गुरुताम् आयुरारोग्यसौख्यम् नारायणाखिलगुरो भगवन्नमस्ते। I'd like to thank Ekal for this opportunity.